इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्री मोदी नेपालस्य प्रधानमन्त्रिणा पुष्पकमलदहाल प्रचण्डेन सह नवदिल्लीनगरे वार्ताम् अकरोत्। उभौ नेतारौ विभिन्नेषु सप्तसन्धिपत्रेषु हस्ताक्षरमपि कृतवन्तौ। केन्द्रीय गृहमन्त्रिणा अमितशाहेनोक्तं यत् केन्द्रं मणिपुरे शान्तिस्थापनाय प्रतिबद्धमस्ति। गृहमन्त्रिणा प्रोक्तं यत् प्रत्येकं मृतकस्य परिजनेभ्यः 10 लक्षरूप्यकाणां साहाय्यं प्रदास्यते। 19 किलोग्रामस्य वाणिज्यिक महानस वात्यन्धनयुतभाण्डस्य मूल्यं 83 रूप्यकम् अपचितम्। रक्षामन्त्रालयेन लद्दाख प्रशासनस्य भारतीय वायुसेना विमानेषु केन्द्रशासित प्रदेशस्य नागरिकाणां कृते विमानयात्रा सौविध्यस्य पुनरारम्भाय कृतप्रस्तावस्य अनुमोदनं स्वीकृतम्। अपि च हॉकी क्रीडायाम् अद्य रात्रौ ओमान नगरस्य सालालाह क्रीडा संकुलस्य मध्ये पुरुष कनिष्ठ एशिया चषकस्य शिखर संघर्षे पूर्व विजेता भारतदेशः पाकिस्तान देशं विरुध्य क्रीडिष्यति। अथ वार्ताः विस्तरेण। 75-तमस्य संस्कृत पत्रकारिता दिवसस्य सर्वेभ्यः श्रोतृभ्यः हार्दाः शुभाशयाः। प्रधानमन्त्री मोदी नेपालस्य प्रधानमन्त्रिणा पुष्पकमलदहाल प्रचण्डेन सह नवदिल्लीनगरे वार्ताम् अकरोत्। उभौ नेतारौ विभिन्नेषु सप्तसन्धिपत्रेषु हस्ताक्षरमपि कृतवन्तौ। विचार विमर्शकाले उभौ नेतारौ अर्थव्यवस्था, ऊर्जा, आधारभूत संरचना, शिक्षा, जनसम्पर्कादि क्षेत्रेषु भारत नेपाल सम्बन्धान् वर्धयितुं स्वप्रतिबद्धतां पौनःपुन्येन प्रकटितवन्तौ। उभयोः देशयोः प्रतिनिधिमण्डलस्तरीय वार्तायां नैकाः सन्धयः जाताः। उभौ प्रधानमन्त्रिणौ संयुक्तरूपेण बथनाहा इत्यतः नेपाल कस्टम यार्ड इत्यमुं प्रति भारतीय रेलमार्गस्य मालवाहकयानं हरितध्वज प्रदर्शनपूर्वकं प्रचालितवन्तौ। तौ रूपैडिह, नेपालगंज, सुनौली, भैरवा इत्येतेषु मध्ये एकीकृत चेकपोस्ट इति निरीक्षण केन्द्रस्यापि उद्घाटनं कृतवन्तौ। ताभ्यां मोतिहारी, अम्लेवगुज, तैल पाइपलाइन इत्यस्य द्वितीय चरणीय परियोजनाया शिलान्यासोऽपि कृत। द्वाभ्यां नेतृभ्यां गोरखपुर न्यू बुटोल उपकेन्द्रयो 400 केवी परिमिताया सीमापार संचरण रेखाया निर्माणकार्यमपि आरब्धम्। संयुक्त वार्ताहर समागमं सम्बोधयन् प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् यत् 2014-तमे वर्षे नेपालदेशस्य प्रथमयात्रायां भारत नेपाल सम्बन्धानां कृते यत् HIT प्रविधेः घोषणा आसीत् तदनुगुणं विगत नववर्षेषु अनेक क्षेत्रेषु अनेकाः महत्वपूर्णाः उपलब्धयः प्राप्ताः। श्रीमोदी अवदत् यत् अद्य पारगमन सन्धिः सम्पन्ना यया द्वयोः राष्ट्रयोर्मध्ये सम्पर्कं वर्धयिष्यति। सः इत्यपि अवदत् यत् भारतेन आगामिषु 10 वर्षेषु नेपालतः 10,000 मेगावाट परिमितस्य विद्युत आयातस्य लक्ष्यं निर्धारितमस्ति। प्रधानमन्त्रिणा उक्तं यत् अस्माकं निर्णयः अस्ति यत् रामायण परिपथ सम्बद्धाः परियोजनाः त्वरया सम्पन्नाः भवेयुः, येन द्वयोः देशयोः सांस्कृतिक धार्मिक सम्बन्धाः आधिक्येन वर्धिताः स्युरिति। नेपालस्य प्रधानमन्त्री पुष्पकमलदहाल प्रचण्डः स्वसम्बोधने प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतस्य आर्थिक विकासस्य प्रशंसाम् अकरोत्। सः अवदत् भारतस्य नेपालस्य च सम्बन्धः युगपुरातनः बहुपक्षीयश्च अस्ति। नेपालस्य प्रधानमन्त्री अद्य सायंकाले राष्ट्रपति द्रौपदी मुर्मुना, उपराष्ट्रपति जगदीप धनखडेन च सह अपि सम्पर्कं करिष्यति। अद्य प्रातः नेपालस्य प्रधानमन्त्री राजघाटं गत्वा महात्मा गान्धिनं श्रद्धाञ्जलिम् अर्पितवान्। सः भारतस्य चतुर्दिवसीयायाम् आधिकारिक यात्रायां ह्यः एव नवदिल्लीनगरं सम्प्राप्तः। गतवर्षस्य डिसेम्बर मासे कार्यभार ग्रहणानन्तरं तस्यैयं प्रथमा द्विपक्षीय विदेश यात्रा अस्ति। श्रीप्रचण्डः श्वः उज्जैन इन्दुरयोश्च भ्रमणं करिष्यति। केन्द्रीय गृहमन्त्रिणा अमितशाहेनोक्तं यत् केन्द्रं मणिपुरे शान्तिस्थापनाय प्रतिबद्धमस्ति।
अद्य इम्फाले एकस्मिन् संवाददातृ सम्मेलने श्रीशाहः अवोचत् यत् राज्ये हिंस्रघटनानाम् अन्वीक्षणाय उच्चन्यायालयस्य सेवानिवृत्त न्यायाधीशस्य अध्यक्षतायाम् एका समितिः निर्मास्यते। केन्द्रीयान्वीक्षणाभियानस्य विशेषदलमपि राज्ये हिंस्रघटनानाम् अन्वीक्षणं करिष्यति। तेन मणिपुरस्य निवासिनः आश्वासिताः यत् भेदभावं विना अन्वीक्षणं विधास्यते, अपराधिभ्यश्च दण्डः दास्यते। संस्कृतवार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी जम्मूकश्मीरस्य बारामूला जनपदे नैकासां महत्वपूर्ण आधारभूत परियोजनानां उद्घाटनस्य प्रशंसाम् अकरोत्। जम्मूकश्मीरस्य उपराज्यपाल कार्यालयस्य ट्वीट सन्देशस्य प्रत्युत्तरे प्रधानमन्त्रिणोक्तं यत् आरब्धाः विकासपरियोजनाः जम्मूकश्मीरस्य निवासिनां विशेषतया आकांक्षी जनपदवासिनां गुणवत्तापूर्णजीवनं प्रति केन्द्रप्रशासनस्य प्रतिबद्धतायां प्रमाणं विद्यते। विदेशमन्त्री सुब्रह्मण्यम् जयशंकरः अद्य दक्षिणाफ्रीका नामीबिया चेति राष्ट्रयोः यात्रायै यास्यति। यात्रायाः प्रथमचरणे डॉ जयशंकरः दक्षिणाफ्रीकायाः कैपटाउन नगरे ब्रिक्स विदेशमन्त्रिणाम् उपवेशने उपस्थास्यति। सः दक्षिणाफ्रीकायाः विदेशमन्त्रिणा नलेदी पंडोर इत्यनया सह द्विपक्षीयोपवेशनं करिष्यति। डॉ जयशंकरः दक्षिणाफ्रीकायाः राष्ट्रपतिना अथ ब्रिक्स विदेशमन्त्रिभिश्च साकं द्विपक्षीयोपवेशनानि कर्तुं शक्नोति। श्रीजयशंकरः केपटाउन नगरे भारतीय प्रवासिभिः च समं संवादमपि करिष्यति। अनन्तरं विदेशमन्त्री आगामि रविवासरात् मंगलवासरं यावत् नामीबियायाः यात्रारतो भविष्यति। एषा कस्यापि भारतीय विदेशमन्त्रिणः प्रथमा नामीबिया यात्रा भविष्यति। 19 किलोग्रामस्य वाणिज्यिक महानस वात्यन्धनयुतभाण्डस्य मूल्यं सार्धत्र्यशीति रूप्यकम् अपचितम्। अधुना दिल्लीनगरे एतादृशस्य व्यावसायिकस्य सवातभाण्डस्य मूल्यं 370 रूप्यकाणि भविष्यति। कोलकातानगरे तु 570 रूप्यकाणि, मुम्बईनगरे 25 रूप्यकाणि च भविष्यति। चेन्नईनगरे अधुना अस्य मूल्यं 37.9 रूप्यकाणि भविष्यति। गतमासे प्रतिभाण्डस्य मूल्ये 75.1 रूप्यकाणाम् अपचिति आसीत्। जम्मूकश्मीरे अद्य साम्बामण्डले अन्ताराष्ट्रिय सीमायां सतर्कैः सीमासुरक्षाबलस्य सैनिकैः एकः सन्दिग्धः पाकिस्तानी आक्रमणकारी गोलिकाभिः मारितः। साम्बाक्षेत्रस्य मंगुचक सीमाकेन्द्रस्य समीपे प्रातः प्रायः 10:03 एषा घटना अभवत्। तत्र अन्वेषणकार्यक्रमः सघनतया समारब्धः अस्ति। रक्षामन्त्रालयेन लद्दाख प्रशासनस्य भारतीय वायुसेना विमानेषु केन्द्रशासित प्रदेशस्य नागरिकाणां कृते विमानयात्रा सौविध्यस्य पुनरारम्भाय कृतप्रस्तावस्य अनुमोदनं स्वीकृतमस्ति। उपराज्यपालः ब्रिगेडियर बीडी मिश्रः एकस्मिन् ट्वीट माध्यमेन उक्तवान् यत् लद्दाखी नागरिकाणां आईएएफ विमानेष् यात्रायाः अनुरोधः भारत सर्वकारेण अनुमोदितः अस्ति। विविधराज्येष् लोकभाषा संरक्षणाय संवर्धनाय च आकाशवाणी कार्यमाचरति। अस्मिन्नेव क्रमे नागालैण्डे आकाशवाण्याः कोहिमा केन्द्रम् अद्यारभ्य पोचूरी लोकभाषायां वार्ताप्रसारणं करिष्यति। एतत् प्रसारणं प्रातः 11:35 भविष्यति। आकाशवाणी कोहिमा केन्द्राच्च 55:11 एतस्य प्रसारणं करिष्यति। आकाशवाण्याः दूरदर्शनकेन्द्रं च कुमाऊनी लोकभाषायाम् अद्य वार्ता आरभते। अन्ते क्रीडावार्तायां, हॉकी क्रीडायाम् अद्य रात्रौ ओमाननगरस्य सालालाह क्रीडासंकुलस्य मध्ये पुरुष कनिष्ठ एशिया चषकस्य शिखरसंघर्षे पूर्वविजेता भारतदेशः पाकिस्तानदेशं विरुध्य क्रीडिष्यति। भारतीय समये रात्रौ 9:30 क्रीडारप्स्यते। साम्प्रतं यावत् अस्यां स्पर्धायां भारतं पाकिस्तानं च अपराजितौ स्तः। उपान्तिमक्रीडायां भारतं कोरियागणराज्यं 9-1 पराजितवान्। पुरुष कनिष्ठ एशिया चषक हॉकी स्पर्धा 8 वर्षाणाम् अनन्तरं भवति इति वार्ताः।